श्रीनिर्गुण पादुका प्रेमरूपे महारुद्रा वज्र हनुमान मारुती वनारे अंजनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊठवि बले सौख्यकारे शोकहर्ता धूत वैष्णव गायका दीनानाथा रूपा सुन्दरा जगदंतरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचले बाहो आवेशे लोटला पुरे कालाग्नि कारा देखता कापति भये ब्रह्माण्डे माईली नेणो आवळे दन्तपङ्की नेत्राग्निलिल्या ज्वाला भुपुटी ताटिल्या वळे पुच्चते मुर्डिले माथा किरिटी कुंदले वरी सुवर्णकटिका कटिका सोटी धंडा किंखिनिलांगला ठकारे पर्वता ऐसा तका सरपातलू जबलांग पाहता मोठे महाविद्युल्लते परी उटिचा कोटी उड्डाणे जे पावे उत्तरे कडे मन्दा सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला नेला आला मनोगति मनासे टाकिले मागे गति सी तु अनुपासोनि ब्रह्माण्डा एत जातसे तया सी तुळणा कोठे मेरु रधा ब्रह्माण्डा भोमते वेढे भज्रपुच्छ तयासि से पुरणा कृते ब्रह्मांडे पाहता नसे आरक्त देखिले डोळा ग्रासिले सूर्यमण्डळा वाडता वाडता वाढे भेदिले शून्यमण्डळा धनधान्य पशुवृद्धे पुत्रपौत्र समस्तहि पावते रूपविद्यादे स्तोत्रपाठे करोनिया भूतप्रेत समन्धादि रोगव्याधि समस्तहि नासति तूतते चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले बले दृढदेवो निःसन्देवो गुणे रामदासे अग्रकर्णु कपिकुलासि मण्डणू रामरूपी अन्तरात्मा दर्शने दोष नासति भीमरूपी महारुद्रा वज्रहनुमान मारुते नारी अञ्जनी सूता रामदूता प्रभञ्जना महाबले प्राणदाता सकला ऊठी बले सौख्यकाले शोकहर्ता दूत वैष्णव गायका दीनानाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवंता पुण्यशीला पावना परितोषका ध्वजाङ्गे ऊचलि बाहो आवेशे लोटलापुरे कालाग्नि देखता कापति भये ब्रह्माण्डे मायिली नेणु आवळे दन्तपङ्कति ज्वाळा भुपुटी तातिल्या वळे पुच्छते मुरडिले माथा किरीटि कुण्डले वरी सुवर्णकटिका सोटी घण्टा किङ्किनिलाङ्गला ठकारे पर्वता ऐसा नेटका सडपातळु पाहता मोठे महाविद्युल्लते परि कोटिचा कोटि उड्डाणे झे पावे उत्तरे कडे मन्दात्रि सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला मागुटी आला गेला मनोगती मनासि टाकिले मागे गतिसि तुलना नसे अणुपासो नि ब्रह्माण्डा एव ढावोत जातसे तयासि तुलना कोठे मेरुमन्दार धाकुटे ब्रह्माण्डा भोमते वेढे वज्रपुच्छे करुषके तयासि तुलना कैची ब्रह्माण्डे पाहता नसे आरक्तदेखिले डोळाग्रासिले सूर्यमण्डला ढका बाढका वाढे भेदिले शून्यमण्डला धन धान्य पशुवृद्धि पुत्रपौत्र समस्तै पावति रूप विद्यादि स्तोत्रपाठे करोण्या भूतप्रेत सम्बन्धादि रोगव्याधि समस्तै नासति टति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा श्लोके लाभे शो भले दृढदेवो निस्सन्देहो संख्याचन्द्रकला गुणे रामदासी अग्रवर्णु कपिकुलासि मण्डणु रामरूपी अन्तरात्मा दर्शने दोषना सती भीमरूपी महारुद्रा वज्रहनुमान मारुति वनारि अञ्जनी सूता रामदूता प्रभञ्जना महाबली प्राणदाता सकला ऊठवि बले सौख्यकारी शोकहर्ता धूत वैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदन्तरा पाताल देवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे कोचली बावो आवेशे लोटला पुरे कालाग्नि कालरुद्राग्नि देखता कापते भये ब्रह्माण्डे मायिनी नेणो आवळे दन्तपङ्गति नेत्राग्नि चालिल्या ज्वाळा भ्रुकुटी ताचिल्या भये उच्चते मुरुडिले माथा किरिटे कुण्डले वरे सुवर्णकटिका सोटी घण्टा किङ्किणिलाङ्गला ठकारे पर्वता ऐसा नेतका पाहता मोठे महाविद्युल्लते परि कोटिचा कोटि उद्दाणे झे पावे उत्तरे कडे मन्दात्रि सारिखा द्रोणु क्रोधे उत्पाटिला बले आणिला मागुति नेला आला गेला मनोगति मनासि टाकिले मागे गतीसी सि तुलनानसे अणुपासो निब्रह्माण्डा एव जातसे तयासि पूर्णा गोधे मेरुमन्दा र ब्रह्माण्डा भोगतेया सी दूरणा कैचि ब्रह्माण्डी आरक्तदे डोला ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य पशुवृद्धि पुत्रपौत्र समस्त पावति रूपविद्यादि स्तोत्रपाठे करोमि या भूतप्रेतसम्बन्धादिरोगव्याधि समस्त हि नासति तूटति चिन्ता आनन्दे भीमदर्शने हे धरा श्लोके दाभले शोभले बलि दृढदेवो निस्सन्देवो संख्याचन्द्रकला गुणे रामदासी अग्रगरु कपिकुलासि मण्डणुः रामरूपी अन्तरात्मा दर्शने दोष श्री सति इति श्रीरामदासकृतसङ्कटनिरसनं मारुतिस्तोत्रं सम्पूर्णम्